यथा सर्वविद्यगतयक्ष्मगोगमना असत् अध्यवोचतदिवक्ता प्रथमो दैव्योऽभिषग् अहेतश्च सर्वाण्यम्भयन् सर्वास्सयादधान्यः असौ यस्ताम्रो अरुणवतव पृस्सुमङ्गलः ये जयमागो रुद्रा अभितो दिक्षश्रिता सहस्रसो वैशाखं हेड ईमहे असव्यो वसत्पतिनीलग्रीवो विलोहिताः उदैनं गोपादृशतदृशतदहार्यः उदैनं विश्वाभूतानिदृष्टात्मयाजनाः नमोस्तवीरग्रीवाय सहस्राक्षाय मेधुषे अथो ये अस्य सत्त्वानोऽहं तेभ्यो नमः प्रमुञ्च धन्वरत्वोभयोरात्रयोर्या याश्च ते हस्तशवपराता भगवोपा अवदत्यथर्पगोदहस्राक्षरसेषुषे निशीत्य संज्ञानां मुखा सुमना भवा विद्यन्धनकवर्तिना विसंयो बाणवागुंवता अने सन्नस्येषव आभुरस्य निषङ्गतिः याते तस्मै दृष्टमहस्ते बभूवते धनुः तयास्मान् विस्मतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधाय नाददाय दृष्टवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मार्वणक्तु विस्मतः अथो यैषुदिस्तवारे अस्मिन् निधेहितो नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे दिशाञ्चपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जनाय द्विषेमदेवतीना पतये नमो नमो वृषाय व्याधिनेन्नाना पतये नमो नमो हरिकेशाय पवीतने पुष्टाना पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो पुत्राय ददाविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः भुवत्तये वारिवस्पदायोषधीनां पतये नमो नमः ध्वजाय कृतयदेवतीनां पतये नमो नमः कृष्णवेदाय धावते तस्मनां पतये नमः तमसः मानाय व्याधिनीनां पतये नमो नमः प्रगभाय विषङ्गेस्तेनानां पतये नमो नमो निषङ्गेय विशुद्धमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परितरायारण्यानां पतये नमो नमः सृगाविभ्यो जिघागोदभ्यो विष्णुतां पतये नमो नमो समभ्यो मक्तञ्जरभ्यः प्रकुन्तानां पतये नमो नमः उष्णीशने गिरिजराय गुरुञ्चानां पतये नमो नमः विषुमभ्यो तन्वाविद्भ्यश्च ओ नमो नमः आतन्वानेभ्यः प्रतितदानेभ्यश्च ओ नमो नमः आयच्छभ्यो विश्रियभ्यश्च ओ नमो नमोऽस्यभ्यो विद्यभ्यश्च ओ नमो नमः आसीनेभ्यः शयानेभ्यश्च ओ नमो नमः स्वभद्भ्यः जाग्रद्भ्यश्च ओ नमो नमस्तिष्ठभ्यः दावद्भ्यश्च ओ नमो नमः सभाभ्यः सभापतिभ्यश्च ओ नमो नमः अश्वेभ्यः स्वपतिभ्यश्च ओ नमः नमः आव्याधिनीभ्यः विद्यन्तेभ्यश्च ओ नमो नमः उगणाभ्यस्त्रगोहदेभ्यश्च ओ नमो नमः गृत्सेभ्यो गृत्सपतिभ्यश्च ओ नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च ओ नमो नमः गणेभ्यो गणपतिभ्यश्च ओ नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च ओ नमो नमः महद्भ्यः कुल्लकेभ्यश्च ओ नमो नमः रथेभ्यो रथेभ्यश्च ओ नमो नमः रथेभ्यो रथपतिभ्यश्च ओ नमो नमः सेनाभ्यश्च ओ नमो नमः क्षत्रभ्यः सङ्ग्रहेभ्यश्च ओ नमो नमः तक्षभ्यो रथगारेभ्यश्च ओ नमो नमः कुलालेभ्यः कर्मारेभ्यश्च ओ नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च ओ नमो नमः इषुकृभ्यो धन्वकृभ्यश्च ओ नमो नमो मृगयुभ्यः स्वरिभ्यश्च ओ नमो नमः स्वाभ्यः स्वपरिभ्यश्च ओ नमः नमो भवाय च रुद्राय च नमः सर्वाय च विष्णुपतये